स्वागतम छात्राः सर्वेभ्यः स्वागतम। अद्य वयम् जननी तुल्य वत्सला इति दशमी कक्षायाः अभ्यासं संपादयामः। दशमी कक्षायाः पाठः वर्तते जननी तुल्य वत्सला। जनन्याः समान प्रीतिं वयम् अवगतवन्तः। इदानीं तस्य पाठस्य अभ्यासं संपादयामः। जननी तुल्य वत्सल एतस्य अभ्यासं एवमस्ति। प्रथमः अभ्यासः भवतां पुरस्तात् एवम् आगच्छति। प्रथमः अभ्यासः एकपदेन उत्तरता। वृषभः दीनः इति जानन् अपि कः तं नुद्यमानः आसीत् इति प्रथमः प्रश्नः। द्वितीयः प्रश्नः, वृषभः कुत्र पपात। तृतीयः प्रश्नः, दुर्बले सुते कस्याः अधिका कृपा भवति। चतुर्थः प्रश्नः, कयोः एकः शरीरेण दुर्बलः आसीत्। पञ्चमः प्रश्नः, चण्डावातेन मेघरवैश्च सह कः समजायत। एवं सति इदानीम् एकैकस्यापि प्रश्नस्य उत्तरं पश्यामः। प्रथमं प्रश्नमवगच्छन्तु, यतः सप्त एव पाठास्सन्ति अस्मिन् वर्षे, तत्रापि चत्वारः समाप्ताः। किञ्चित् मन्दं मन्दं चलामः, स्पष्टं ज्ञात्वा चलामः। वृषभः दीनः इति जानन् अपि कः तं नुद्यमानः आसीत्। कः नुद्यमानः आसीत्? उत्तरं, कृषकः। कः नुद्यमानः आसीत्? कृषकः। एकपदेन उत्तरता, कृषकः इति। स्पष्टं कथं भवति? वृषभः दीनः इति जानन्नपि कः तं नुद्यमानः आसीत्? उत्तरं, कृषकः। लिखन्तु, सुस्पष्टं लिखन्तु। वृषभः कुत्र पपात। वृषभः कुत्र पपात? वृषभः भूमौ पपात। वृषभः भूमौ पपात। तृतीयः प्रश्नः, दुर्बले सुते कस्याः अधिका कृपा भवति। दुर्बले सुते कस्याः अधिका कृपा भवति? उत्तरं, जनन्याः। उत्तरं, जनन्याः इति भवति। चतुर्थः प्रश्नः, कयोः एकः शरीरेण दुर्बलः आसीत्। कयोः एकः शरीरेण दुर्बलः आसीत्? वृषभयोः। वृषभयोः अथवा बलिवर्धयोः। बलिवर्धयोः। कयोः एकः शरीरेण दुर्बलः आसीत्? उत्तरं, बलिवर्धयोः अथवा वृषभयोः। अन्तिमः प्रश्नः, चण्डावातेन मेघरवैश्च सह कः समजायत। चण्डावातेन मेघरवैश्च कः समजायत? कः जायत? सुवर्षः। सुवर्षः, सुवृष्टिः। समजायत, सुवृष्टिः। प्रवर्षः, पुस्तके पदं किमस्ति? प्रवर्षः इति अस्ति। स्पष्टं? पुनरेकवारं प्रत्येकं प्रश्नं पठामि, उत्तरं च वदामि। वृषभः दीनः इति जानन् अपि कः तं नुद्यमानः आसीत्? कृषकः। उत्तरम्,
उत्तरं कृषकः। वृषभः कुत्र पपात? उत्तरं भूमौ। दुर्बले सुते कस्याः अधिका कृपा भवति? उत्तरं जनन्याः। कयोः एकः शरीरेण दुर्बलः आसीत्? उत्तरं बलिवर्धयोः। चंडावातेन मेघरवैश्च सह कः समजायत? उत्तरं प्रवर्षः इति भवति। अनन्तरं अनन्तर अभ्यासं पश्यामः। अनन्तर अभ्यासः अस्ति अधोलिखितानां प्रश्नानां उत्तराणि संस्कृतभाषया लिखत। इदानीं पूर्णवाक्येन उत्तरं लेखनीयं भवति। यू हाव् टु रैट् द आन्सर् वित् फुल् सेण्टेन्स्। स्पष्टं? कृषकः किं करोति स्म? कृषकः किं करोति स्म? माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म? माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म? सुरभिः इन्द्रस्य प्रश्नस्य किमुत्तरं ददाति? चतुर्थः प्रश्नः, मातुः अधिका कृपा कस्मिन् भवति? मातुः अधिका कृपा कस्मिन् भवति? इन्द्रः दुर्बलवृषभस्य कष्टानि अपाकर्तुं किं कृतवान्? षष्ठप्रश्नः, जननी कीदृशी भवति? सप्तमप्रश्नः, पाठेस्मिन् कयोः संवादः विद्यते? पाठेस्मिन् कयोः संवादः विद्यते? उत्तराणि पश्यामः। कृषकः किं करोति स्म? कृषकः किं कर पश्यन्तु कृषकः किं करोति स्म इति प्रश्नः। कृषकः बलिवर्धाभ्यां क्षेत्रकर्षणं करोति स्म? उत्तरं किम्? कृषकः बलिवर्धाभ्यां क्षेत्रकर्षणं करोति स्म। स्पष्टं? पुनरेकवारं वदामि, कृषकः किं करोति स्म? कृषकः बलिवर्धाभ्यां क्षेत्रकर्षणं करोति स्म। माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म? माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म इति द्वितीयः प्रश्नः। माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म इत्यस्य उत्तरं पश्यामः। पश्यन्तु, भूमौ पतिते स्वपुत्रं दृष्ट्वा, भूमौ पतिते स्वपुत्रं दृष्ट्वा सर्वधेनूनां माता सुरभिः अश्रूणि मुञ्चति स्म। अत्र पश्यन्तु पुनः, भूमौ पतिते स्वपुत्रं दृष्ट्वा, भूमौ पतिते स्वपुत्रं दृष्ट्वा इति लिखन्तु उत्तरं। माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म? भूमौ पतिते स्वपुत्रं दृष्ट्वा माता सुरभिः अश्रूणि मुञ्चति स्म इति उत्तरं भवति। सुरभिः इन्द्रस्य प्रश्नस्य किमुत्तरं ददाति? सुरभिः इन्द्रस्य प्रश्नस्य किम् उत्तरं ददाति? उत्तरं पश्यामः। उत्तरं वदति, विनिपातो न वः कश्चित् दृश्यते त्रिदशाब्दिपा, अहं तु पुत्रं शोचामि। किमुत्तरं ददाति? अहं तु पुत्रं शोचामि इति माता वदति, सुरभिः इन्द्रं प्रति वदति। सुरभिः इन्द्रस्य प्रश्नस्य उत्तरम् अहं तु पुत्रं शोचामि इति ददाति। मातुः अधिका कृपा कस्मिन् भवति? मातुः लिखन्तु, उत्तरं वदामि,
मातुहु अधिका कृपा दीने पुत्रे भवति। मातुहु अधिका कृपा दीने पुत्रे भवति। इंद्रः दुर्बल वृषभस्य कष्टानि अपाकर्तुं किं कृतवान्। इंद्रः दुर्बल वृषभस्य कष्टानि अपाकर्तुं प्रवर्षं कृतवान्। किं कृतवान्? प्रवर्षं। जननी कीदृशी भवति। जननी तुल्यवत्सला भवति। पाठस्य नाम एव जननी तुल्यवत्सला भवति। पाठेस्मिन् कयोः संवादः विद्यते। पाठेस्मिन् सुरभि इंद्रयोः सुरभि हाइफन इंद्र सुरभि इंद्रयोः संवादः दृश्यते। सुरभि इंद्रयोः संवादः दृश्यते। पुनरेकवारं पश्यामः। कृषकः किं करोति स्म? कृषकः बलिवर्धाभ्यां क्षेत्रकर्षणं करोति स्म। माता सुरभिः किमर्थम् अश्रूणि मुञ्चति स्म? माता भूमौ पतितं पुत्रं दृष्ट्वा अश्रूणि मुञ्चति स्म। सुरभिः इन्द्रस्य प्रश्नस्य किमुत्तरं ददाति? सुरभिः इन्द्रस्य प्रश्नस्य उत्तरम् अहं तु पुत्रं शोचामि इति ददाति। मातुः अधिका कृपा कस्मिन् पुत्रे भवति? मातुः अधिका कृपा दीने पुत्रे भवति। दीने पुत्रे भवति। इन्द्रः दुर्बलवृषभस्य कष्टानि अपाकर्तुं किं कृतवान्? इन्द्रः दुर्बलवृषभस्य कष्टानि अपाकर्तुं सुवर्षं कृतवान्। जननी कीदृशी भवति? जननी तुल्यवत्सला भवति। पाठेस्मिन् कयोः संवादः विद्यते। पाठेस्मिन् सुरभि इन्द्रयोः संवादः दृश्यते। एवम् अद्य अस्माभिः एकपदेन प्रथमं जननी तुल्यवत्सला इति पाठस्य अभ्यासस्य आरम्भः कृतः। अनन्तरं प्रथमः अभ्यासः एकपदेन उत्तरत इति अभ्यासः सम्पादितः। द्वितीयः अभ्यासः अस्ति अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया लिखत इति अस्ति। अतः अस्माभिः अत्र सप्तप्रश्नानाम् उत्तराणि सम्यक् सम्पादितम्। अग्रिमकक्षासु वयं तृतीयम् अभ्यासं सम्पादयामः। तत्पूर्वं भवन्तः सर्वे छात्राः पुनरेकवारं गृहेषु स्थित्वा जननी तुल्यवत्सला इति पाठस्य सम्यक् सारांशं जानन्तु। सुखेन जीवन्तु, सन्तुष्टाः भवन्तु, स्वगृहे भवन्तु, स्वस्थाः भवन्तु। भवतु शुभदिनं, भवतु अनुदिनम्।